नमस्सर्वेभ्यः। अद्य तिङन्तप्रक्रियायां चतुःपञ्चाशः पाठः, जनवरी मासस्य तृतीयः दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। Well, welcome back after the long unintended break. Somehow, I mean, since almost the past 6 months, I've been thinking, okay, only two more ganas to go, two more ganas to go. And it keeps going on and on. Let's hope at least this time we'll be able to take it to completion. Punaravartanam adadiganasya धातूनां रूपसिद्धिः आरब्धा। अदादिगणः धातुपाठक्रमे द्वितीयः गणः, अस्माभिः अधीयमाने क्रमे तु अन्तिमः गणः। अदभक्षणे इत्यारभ्य नुङ् अपनयने इत्येतत् पर्यन्तं द्विसप्ततिः धातवः अदादिगणे अन्तर्भवन्ति। तत्र विशिष्य कस्यापि विकरणस्य विधानं नास्ति इत्यतः औत्सर्गिकतया कर्तरि शप् इति शप् विकरणप्रत्ययः भवति। तस्य शपः अदिप्रभृतिभ्यः शपः इत्यनेन लुक् भवति। एवं सति सर्वाणि अङ्गानि शपः शपि कृते लुप्ते च सर्वाणि अङ्गानि अनदन्तानि सम्पद्यन्ते। यतोहि धातुपाठे कुत्रापि अदन्तः धातुः नास्ति, चुरादिगणं विहाय कुत्रापि अदन्तः धातुः नास्ति। अतः सर्वे धातवः अनदन्ताः इत्यतः अङ्गम् अनदन्तम्। अनदन्तेभ्यः अङ्गेभ्यः एते प्रत्ययाः योज्यन्ते, सर्वदा स्मर्तव्याः। तत्र अदादिगणे अजन्तधातूनां रूपसिद्धिः किञ्चिदधीत, आकारान्तानाम् इकारान्तानां च रूपसिद्धिः तत्किञ्चित् पुनरावर्त्य अग्रे सरामः। आकारान्तेभ्यः धातुभ्यः प्रत्ययेषु लङ्शाकटायनस्यैव इत्यनेन अन् झि इत्यस्य स्थाने जुस् आदेशः विकल्पेन विधीयते। अतः प्रत्ययद्वयं भवति अन् उः। आकारान्तेभ्यः धातुभ्यः एतत् स्मर्तव्यम्। तत्र वा इति धातुः, तस्य रूपसिद्धौ अङ्गकार्यं किमपि नास्ति, केवलं सन्धिकार्यं। सवर्णे परे अकस्सवर्णे दीर्घः, अमि परे अमिपूर्वः इति पूर्वरूपं, जुसि उस्यपदान्तात् इत्यनेन पररूपम् इत्येतानि सन्धिकार्याण्येव भवन्ति। वाति वातः वान्ति इत्यादीनि रूपाणि। भादिगणे यः गाङ् धातुः गाङ्गतौ इति, तस्यापि एवमेव रूपाणि। गाङ् धातुः आत्मनेपदी ङित्वात् तत्रापि सवर्णेश्वरे सवर्णदीर्घः, असवर्णे वृद्धिरेचि एचिपरे वृद्धिः, अन्यत्र आद्गुणः इत्यनेन गुणः। गाते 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 इत्यादीनि रूपाणि दृष्टानि। दरिद्रा इति धातुः आकारान्तः, तस्य विशेषः जक्षित्यादयश्शट् इति सूत्रेण अभ्यस्तसंज्ञा भवति। यत्र यत्र अभ्यस्तसंज्ञा तत्र त्रिषु स्थलेषु भेदः भवति। अति अतु झि इत्यस्य स्थाने झोन्तः इति अन्तादेशं बाधित्वा अदभ्यस्ताद् इत्यनेन अदादेशः भवति। लङ्लकारे सिजभ्यस्तविधिभ्यश्च इत्यनेन नित्यं जुस् आदेशः भवति। इत्येते त्रयः प्रत्ययाः भिद्यन्ते अनदन्ताङ्गेभ्यः। तेषु प्रत्ययेषु कृतेषु दरिद्राधातोः अङ्गकार्यद्वयं दृश्यते। इद्दरिद्रस्य इत्यनेन इदादेशः विधीयते।
हलादौ प्रत्यये, हलादौ अपिति प्रत्यये, अजादौ अपिति श्नाभ्यस्तयोरातः इत्यनेन अन्त्यस्य आकारस्य लोपः विधीयते। दरिद्र अति, दरिद्राति, दरिद्रितः, दरिद्रति, दरिद्रासि, दरिद्रितः, दरिद्रिथ, दरिद्रामि, दरिद्रिवः, दरिद्रिमः इति रूपाणि। हलादौ पिति किमपि कार्यं नास्ति। अजादौ पिति अकसवर्णे दीर्घः इत्यनेन सवर्णदीर्घः अथवा अमिपूर्वः इति पूर्वरूपं। दरिद्राणि, दरिद्राव, दरिद्राम, अदरिद्राम् इत्येतानि रूपाणि। ततः इकारान्ताः धातवः दृष्टाः। इकारान्ताः त्रयः धातवस्सन्ति अनादिगणे। इण्, इक्, इङ्, अनुबन्धरहिताः सर्वेपि इ इत्येव धातवः। अनुबन्धलोपे कृते सर्वत्र इ इत्येव शिष्यते, तथापि रूपे भेदः अस्त्येव। कथं भेदः? इण् गतौ इति धातुः, तस्य पित्सु गुणः, हलादौ पितिगुणः, अजादौ पितिगुणः, अयादेशः। अपित्सु अजादौ सामान्यकार्यं भवति इयङ्। एतत्तु स्मर्तव्यं। रिमेम्बर्, ऐ मीन् बै द टैम् वी हेव् कम् हियर् यू शुड् आल्वेस् बि एबल् टु प्रिडिक्ट् वाट् इस् द जनरल् कार्य फार् अ पर्टिक्युलर् अन्त। से फार् एक्साम्पल् इफ् इट् इस् इकारान्त, यदि इकारान्तः धातुः तर्हि सामान्यं किम्, औत्सर्गिकं कार्यं किं भवति? पित्सु गुणः, अपित्सु, अजादौ, इयङ् आदेशः इत्येव औत्सर्गिकं कार्यम्। एनिथिङ्ग् एल्स् केन् बि एन् एक्सेप्शन्, बट् द नार्मल् रूट् फार् एनि इकारान्त इस् गुण इफ् इट् इस् पित्, एण्ड् इफ् इट् इस् अपित् अजादि देन् इयङ्. सिमिलर्लि इफ् यु टेक् उकारान्त, इट् विल् बि गुण इफ् इट् इस् पित्, एण्ड् इफ् इट् इस् अपित् इट् विल् बि उवङ्. अचिष्णधातु भ्रमाम् इत्यनेन उवङ् आदेशः सामान्यकार्यम्। इफ् इट् इस् ऋकारान्त, सो पित्सु गुणः, अपित्सु अजादौ, यण्, सिन्स् इट् डस् नाट् हाव् कारादेश, सो यु हाव्, इफ् यु हाव् ऋकारान्त, द कामन् कार्य विल् बि यण्. सिमिलर्ली इफ् इट् इस् ऋकारान्त, पित्सु गुणः, अपित्सु, ऋत इद्धातोः इत्यनेन इदादेशः. सो यु शुड् अनलैज् एण्ड् रिमेम्बर् वाट् इस् द नार्मल् कार्य. So always exceptions will be mentioned at that place. So if there is no mention, what would be the samanya karya? It is very very important to remember. Atra yanga adesham badhitva ino yan iti vishesha sutrena yan adeshaha vidhiyate. Ik smarane iti dhatuhu nityam adhipurvaha. Asya dhatuhu sarvada adhi iti upasargena saha eva prayogaha bhavati. Tasya rupani इणः रूपैः समानानि, यतोहि इण्वदिक इति वक्तव्यम् इति वार्तिकम्, अतः इक् स्मरणे इति धातोः इण्वदेव रूपाणि. सो अधि इणः रूपाणि यानि सिद्धानि, तेभ्यः अधि इति उपसर्गः योजनीयः. सो यु फस्ट् प्रिपेर् द रूपास् आफ् इण्, एति इतः यन्ति, देन् एड् अधि, अधि एति, अध्येति, अधीतः, अधीयन्ति इत्यादीनि रूपाणि भवन्ति. इङ् अध्ययने इति धातुः, अयमपि नित्यम् अधिपूर्वः, अयञ्च ङित्वात् अनुदात्तङितात्मनेपदम् इति आत्मनेपदी भवति. तस्य पित्सु गुणः, अपित्सु इयङ् सामान्यम्. सो दिस् इस् द औत्सर्गिक. पित्सु गुणः, अपित्सु, अजादौ, इयङ्. इन् गतौ इत्यस्य तु विशिष्य इणोयण् इति विहितत्वात् यणादेशः भवति. इक् धातोः इण्वदिक इति वक्तव्यम् इति वार्तिकबलात् इणोयण् इत्यनेनैव इणादेशः भवति. तर्हि कथं रूपाणि? वयम् इण् धातुः, तर्हि हलादौ पिति गुणः, एति, एषि, एमि. अजादौ पिति गुणः, अयादेशः. अजादौ अपिति इणोयण् इत्यनेन यणादेशः. अन्यत्र न किञ्चित्, एति इतः यन्ति, एषि इथः इथ, एमि इवः इमः इति रूपाणि. इक् धातोः एति इत्यादीनि रूपाणि, सो दीस् आर् द रेडि फार्म्स् आफ् इण्. तेभ्यः अधि इति उपसर्गः योज्यते. तत्र
इकारादौ प्रत्यये परे सवर्णदीर्घः अन्येषु अजादिषु प्रत्ययेषु परेषु इको यणचि इत्यनेन यणादेशः हलादौ प्रत्यये परे किमपि कार्यं नास्ति अध्येति अधीतः अधीयन्ति अध्येषि अधीतः अधीथ अध्येमि अधीवः अधीमः अध्ययानि अध्ययाव अध्ययाम इत्येवं रूपाणि भवन्ति इक् स्मरणे इति धातोः इङ् अध्ययने इति धातोः पित्सु गुणः अयादेशः अपित्सु अचिष्णधातुभ्रुवाम् इत्यनेन इयङादेशः अतः इयाते इयते इते इयाते इयते अधि इत्यस्मिन् कृते अधीते अधीयाते अधीयते अधीशे अधीयाथे अधीध्वे अधीये अधीवहे अधीमहे इत्येवं रूपाणि भवन्ति अधुना ईकारान्तान् धातून् पश्यामः ईकारान्ताः चत्वारः धातवः अस्मिन् गणे सन्ति वी धातुः गतिव्याप्तिप्रजनकान्त्यसनखदनेषु गतिः मूमेण्ट् व्याप्तिः स्प्रेड् प्रजन टु बेर् कान्ति टु शैन् असनम् असुक्षेपणे टु थ्रो खदनम् फदृभक्षणे एस् अ धातु सो इट् इस् यूस्ड् इन् अ वेरी रेञ्ज् आफ् मीनिङ्ग्स् शिङ् स्वप्ने टु स्लीप् दीधीङ् दीप्तिदेवनयोः वेवीङ् वेतिना तुल्ये वेतिः इस् द वी धातु सो वेवीङ् इस् यूस्ड् इन् द सेम् सेन्सस् एस् द वी धातु दीधीङ् वेवीङ् इत्येतौ छान्दसौ धातु वेदे एव उपयुज्येते वि शीङ् इत्येतौ तु लोके अपि उपयुज्येते नौ वि अनीकारान्त सो द नार्मल् कार्यस् वि धातोः कार्याणि हलादौपिति गुणः सार्वधातुकार्धधातुकयोरिति अजादौपिति गुणः अयादेशः हलादौ अपिति क्षम्यतां सो देर् इस् अ टैपिङ्ग् एरर् हलादौ अपिति किमपि कार्यं नास्ति अजादौ अपिति अचिष्णुधातुभ्रुवाम् इत्यनेन इयङ् आदेशः सो एस् यु केन् सी दिस् इस् द नार्मल् कोर्स् फार् एनी इकारान्त सो पित्सु गुणः अपित्सु इयङादेशः सो हलादौपिति गुणः वे वेति वेषि वेमि इत्यादि अजादौपिति गुणः अयादेशः वि आनि वे आनि वयानि हलादौ अपिति किमपि नास्ति वि इत्येव वीतः वीथः इत्येव रूपाणि अजादौ अपिति अचिष्णुधातुभ्रुवां युवोरियङ् वङौ इत्यनेन इयङादेशः वियन्ति वियन्तु अवियन् सो Anybody wants to take a go at the forms of V? Yes, Paul. Veti. Vitaha. वीतः दियन्ति तस्य वीतः ओके वीतः ओके वीतः देशि वित्थः वीथ वेमि विवः वीमः वेतु वीतात् वीताम् यानि वयानि वयानि वयाव वयाम वेत् अवेत्
avitam avitam avet tam avyam avyan avehe avitam avita avayam aviva avima vyat vyata vyat vi vyat did I make it hasma? Yes. I didn't know. Okay. Viyat, viyatam, viyuhu, viyaha, viyatam, viyata, viyam, viyava, viyama. Viyava, viyama. Yes. So, vidhatoho rupeshu, samanya karyani ikarantasya yat utsargikam tadeva bhavati. Anyesham dhatunam, shing, didhing, veving, ityetayohu रूपेषु कश्चन विशेषः अस्ति शीङ् धातुः तत्र सूत्रद्वयं स्मर्तव्यम् शीङ्सार्वधातुके गुणः इति सूत्रम् अस्ति शीङ्ः इति षष्ठ्येकवचनं सार्वधातुके इति सप्तम्येकवचनं गुणः इति प्रथमैकवचनम् अङ्गाधिकारः शीङ् धातोरङ्गस्य सार्वधातुकप्रत्यये परे गुणः स्यात् सर्वेषु सार्वधातुकप्रत्ययेषु परेषु शीङ् धातोः गुणः विधीयते विशेषविहितत्वात् ङिति च इत्यस्य अपवादः यतोहि पित्सु प्रत्ययेषु सार्वधातुक अर्धधातुकयोः इत्यनेनैव गुणः प्राप्नोति अपित्सु यदि गुणनिषेधः क्रियते तर्हि इदं सूत्रं व्यर्थम् So this sutra makes no sense if we apply Ngiticha. Therefore, in this case, because it specifically says Shinga Sarvadhatuke Gunaha, Ngiticha will not apply. Sarveshu, Pitsu, Apitsu cha Pratyayeshu Pareshu Gunaha Bhavati. So in all cases, all Pratyayas, standard Shidhatu gets Guna because of this sutra. So Shi, Te, Ayamapi, Atmanepadi, Ngitvata, सो ते इति अपित् प्रत्ययः हलादिः अपित् तत्रापि शिङ्गसार्वधातुके गुणः इत्यनेन गुणे शेते शेते शयाते शेरते इति सर्वत्र गुणः भवति इदं प्रथमं सूत्रं शीङ् धातोः विषये द्वितीयमस्ति शीङो रुट् शीङः इति षष्ठ्येकवचनं रुट् इति प्रथमैकवचनम् झः इति अनुवर्तते झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् इति सूत्रक्रमः सो झकारस्य प्रत्ययावयवस्य झस्य अन्तादेशः विधीयते अदभ्यस्तात् अभ्यस्तादङ्गात् परस्य झकारस्य अदादेशः विधीयते आत्मनेपदेषु अनतः अनदन्तादङ्गात् परस्य झकारस्य आत्मनेपदेषु अदादेशः शीङः रुट् तत्र झः इति अनुवर्तते अदभ्यस्तादित्यतः अत् इति अनुवर्तते सो दिस् अत् तस्मिन् सूत्रे प्रथमान्तं किन्तु अस्मिन् सूत्रे षष्ठ्यन्ततया विपरिणम्यते सो वि सी दिस् इन् सम् केसस् ड्यूरिङ्ग् अनुवृत्ति वेन् यु टेक् पदास् फ्रम् प्रीवियस् सूत्रास् एस् अनुवृत्ति नार्मलि द विभक्ति आल्सो विल् रिमेन् द सेम् But there are a few cases where, based on the commentary, we will have to change the vibhakti of the word which we have taken from anuvritti. So here we are taking at from adabhyastat, which is actually prathamanta. But here it is converted into a shashtyanta. The shingaha here is actually panchami, not shashti. So this is actually 5. So panchamyantam. Just one moment.
सो शीङ्गः परस्य झकारस्य यः अदादेशः तस्य रुट् आगमः इति सूत्रार्थः शीङ्गः अङ्गात् परस्य झादेशस्य अतः रुडागमः सो अत् इस् एक्चुअली द स्थानषष्ठी हियर् द अदादेश विच् फालोस् शीङ् गेट्स् रुट् एस् एन् आगम रुट् इत्यत्र रेफः आगमः अद्यन्तौ टकितौ इत्यनेन अदादेशस्य आद्यवयवः सो अट् द बिगिनिङ्ग् आफ् अत् वि एड् ऋ अतः शी अते इत्यस्ति शीङ्गसार्वधातुके गुणः इत्यनेन गुणे शे अते अदादेशस्य रुडागमे कृते शे ऋ अते शेरते शेते शयाते शेरते इति रूपं सूत्रद्वयं स्मर्तव्यं शीङ्धातोः शीङ्गसार्वधातुके गुणः इत्यनेन सर्वेषु सार्वधातुकप्रत्ययेषु परेषु गुणः भवति शिङोरुट् इत्यनेन रुडागमः भवति अदादेशस्य शिङ्धातोः कार्याणि हलादौ पिति अपिति सर्वत्र शिङ्गसार्वधातुके गुणः इत्यनेन गुणः भवति अजादौ पिति अपिति च गुणः अयादेशश्च सो गुणे कृते एचो अयवायावः इत्यनेन अयादेशः अदादेशे विशिष्य गुणः रुडागमश्च भवति अतः सो हलादौ सर्वत्र गुणः शे इति भवति शेते शेषे शेवहे शेमहे इत्यादि अजादौ सर्वत्र गुणः अयादेशः शयाते शे आते शयाते शयाथे शये शयै इत्यादि यत्र यत्र अदादेशः अस्ति तत्र गुणः रुडागमश्च शीङोरुट् इत्यनेन रुटे रुटि शेरते शेरताम् अशेरत इति रूपाणि ओके हिमांशु महोदय शेते शयाते शेरते शेषे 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 शयाथे शेद्वे शये शे वहे शे महे शेताम शयाताम शरताम शेरताम शेरताम सॉरी शेरताम शेष्व शेष्व शया शेष्व शयाथाम शेध्वम शयै शयावहै शयामहै शेत अशेत अशयाताम अशेरत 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 अशेथः अशेथः अशयाथ अशयाथाम अशेध्वम अशयि अशेवहि अशेमहि सॉरी अशयि करेक्ट शयिताम शयिताम शयित शयियाताम सॉरी शयित शयियाताम शयिरन शयिथा शयियाताम शयिथा शयियाताम शयिध्वम शयिय शयि वही शयि मही शयि वही शयि मही सम्यक् सो शीङ् धातोः सर्वत्र गुणः इति एकः विशेषः
शिङोरुट् इति रुडागमः विशेषः. अग्रे अन्यौ द्वौ इकारान्तौ धातु दीधीङ् तथा वेवीङ् एतौ छान्दसौ अर्थात् वेदे एव अनयोः प्रयोगः. जक्षित्यादयः षट् इत्यनेन अभ्यस्तसंज्ञा अपि अस्ति. सो एस् वी सा इन् द प्रीवियस् वन् जक्ष इत्यारभ्य सप्तधातूनाम् अभ्यस्तसंज्ञा अस्ति अदादिगणे. तत्र एतौ धातू अपि अन्तर्भवतः. अपि च विशेषसूत्रद्वयम् अस्ति अत्रापि. दीधीवेवीटाम् इति सूत्रं प्रथमाध्याये प्रथमपादे. वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धिः न धातुलोपार्थधातुके ङिति च दीधीवेवीटाम्. सो दीधीवेवी इटां षष्ठी बहुवचनं. गुणवृद्धिः इको गुणवृद्धिः इत्यतः गुणवृद्धिः इति वर्तते. न धातुलोपार्थधातुके इत्यतः न इति च. सो एतेषां गुणवृद्धिः न स्तः. सो किङिति च इत्येतस्य स अनन्तरं सपदि इदमुच्यते. दीधीवेव्योः इटश्च इट् इत्यनेन इडागमः उच्यते. तस्य च गुणवृद्धिः न स्तः. सो दीस् धातूस् विल् नाट् गेट् ईदर् गुण आर् वृद्धि वाट् एवर् बी द निमित्त. इग्निमित्ते इग्लक्षणनिमित्ते गुणवृद्धिः न स्तः. सो एनी गुण आर् वृद्धि फार् इक् दट् इस् सो दीधी वेवी यु हाव् द फैनल् इक् आर् द इट् वेन् एवर् वि डू इडागम. सो द इडागम विल् नाट् गेट् कन्वर्टेड् टु ईदर् गुण आर् वृद्धि. सो सिमिलर्लि फार् दीस् टु धातूस् देर् इस् नो गुण आर् वृद्धि विच् अप्लैस् इति प्रथमं सूत्रम्. द्वितीयमस्ति यीवर्णयोः दीधीवेव्योः. यी इवर्णयोः सप्तमी, दीधीवेव्योः इति षष्ठी. लोपः इति अनुवर्तते अङ्गाधिकारः. दीधीवेव्योः अङ्गस्य लोपः स्यात् यकारे इवर्णे च परे. सो वेन् फालोड् बै यकारादिप्रत्यय आर् अनिकारादिप्रत्यय that is lopa, the final e kara gets deleted. So you have didhi eeta. Tatra e karasya lope didh eeta iti bhavet. Okay, so didhi eeta eva meva yakara adav pratyaye pare a didhi ya. Satrapi ayam lyap kr ktva ktva क्त्वा प्रत्ययस्य स्थाने ल्यप् आदेशः, अत एव उपसर्गः. सो दट् इस् वै देव् गिवन् द उपसर्ग टु शो दट् ऐ मीन् बिकास् ल्यप् आपरेट्स् ओन्ली इफ् देर् इस् एन् उपसर्ग. सो यु हाव् आदीधी य यकारादौ प्रत्यये परे ईकारस्य लोपे आदीध्य इति रूपं. यकारादौ इकारादौ च प्रत्यये परे दीधीवेव्योः अङ्गस्य लोपः भवति. अत्र एकः प्रश्नः, यकारे परे लोपः कर्तव्यः, अदर्वैस् द फार्म् वुड् बि आदिधीय. इकारे परे लोपः किमर्थः? एवे इवन् इफ् वि डू सवर्णदीर्घ यु विल् स्टिल् हाव् द इकार. वै लोप Any guesses? Here, do we have akarna sidhaka? Shouldn't it be iyang uvanga? Yes. So, always remember akasarane dirghaha is a varna karya. It will always be overruled by the anga karya, which can be either achishna dhatu bhruvam yu or iyang uvanga. Or in this case it is not iyang. So the apavada to iyang vang. Anybody take a guess? As soon as it is anekach. Iyang. Yes. So
as soon as it is anekat. As I said, the normal case for ikaranta is yang, that is providing there is only one ach. As soon as there is the second ach, as you can see, didhi and vevi all have two ach. So, eranekacho asanyoga purvasya. Ehe ivarnanta varnantasya anekachaha angasya asanyoga purvasya yan bhavati. So, in this case, if we did not have the lopa, yadi lopaha nasit na bhavishyat tarhi atra yanadeshaha syat. So, as you can see in the next, the karya for that is that. So, haladau piti apiti cha kimapi karyam na bhavati. Yato hi pitsu didhi vevitam ityanena guna nishedhaha apitsu guna na bhavatyeva. यतो हि इति च इत्यनेनैव गुणनिषेधः सिध्यति कथञ्चित् गुणः न भवति अजादौ पिति अपिति च एरनेकाचो असंयोगपूर्वस्य इत्यनेन यणादेशः एतयोः औत्सर्गिकः सो दिस् इस् आल्सो एन् औत्सर्गिक कार्य प्रोवैडिङ्ग् देर् इस् अनेकाच् सो यदि एकाच् तर्हि इयङ् यदि अनेकाच् तर्हि यण् So again, this is a sutra which should always be remembered. So there are certain, you know, the standard set of sutras which should remain in memory always. The special sutras can always be looked up. But the normal ones like, say, Sarvadhatuka Ardhadhatukayohu or Pugantala Bhupadhasya cha. So guna is always a standard karya. Similarly, yang, uvang and also yan, eranekacho sanyoga purvasya. अत्र अजादौ प्रत्यये अनेन सूत्रेण यण् भवति इकारादौ प्रत्यये परे तु जीवर्णयोः दीधीवेव्योः इत्यनेन ईकारस्य लोपः धातोः ईकारस्य लोपः सो दिस् इस् एक्चुअलि इकारादौ इट् नीड् नाट् बि दीर्घ इकार वेदर् इट् इस् ह्रस्व आर् ईक दीर्घ डजन्ट् म्याटर् सो इवर्णादौ प्रत्यये परे जीवर्णयोर्दीधीवेव्योः इत्यनेन धातोः ईकारस्य लोपः भवति सो दीधीङ् धातोः यत्र यत्र केसरवर्णः दृश्यते तत्र किमपि कार्यं नास्ति सो हलादौ प्रत्यय हलादिषु प्रत्ययेषु परेषु किमपि कार्यं नास्ति दीधी इत्येव अजादिषु प्रत्ययेषु एरनेकाचो संयोगपूर्वस्य इत्यनेन यणादेशः दीध्य दीध्याते दीध्यते दीध्याथे दीध्ये इत्यादीनि रूपाणि इकारादौ प्रत्यये परे सर्वत्र विधिलिङ्लकारे तथा लङ्लकारे उत्तमैकवचने सो दीध दीधी इत्यत्र ईकारस्य लोपः जीवर्णयोर्दीधीवेव्योः इति सूत्रेण अतः दीध अदीधि दीधीत दीधीयाताम् इत्यादीनि रूपाणि मीनाक्षि दीधीते दीध्याते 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 दीध्यते दीधी से दीध्याथे दीधीध्वे दीध्ये दीधीवहे दीधीमहे दीधीताम दीद्याताम दीद्यताम दीधीस्व दीद्याथाम दीदीध्वम दीद्यै दीद्यावहै दीद्यामहै अधीदीत अधिद्याताम् अधीद्यत अधीधीताः अधिध्याताम् अधीध्वम् अधीधीध्वम् अधीधीध्वम् अधीध्यै अधीधि अदीधि अदीधि वही
अधीमहि विधीयताम विधिरन् विधिताः विधीयताम विधिध्वम् विधीय विधिवहि विधिमहि Right. Yes, sorry. What? Avehi verb. How does it form? Avehi. It's also in Dhatu. Avehi. It's Ava Upasarga and Ihi. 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 Eti itaha yanti. Etu itat itam yantu. Ihi. इतात् इतम् इत इहि इति लोट्लकारे मध्यमपुरुषे एकवचने इहि सो अव इहि अव इहि थैंक यू हाँ दीधिंग धातोः इव वेविंग धातोरपि समानानि रूपाणि सो वेविंग इज Exactly the same. So, vevite, vevyate, vevyate, vevishe, vevyate, vevidhve, vevye, vevivahe, vevivahe. Ityevam rupena, samanani rupani bhavanti, veving dhatuhu. Evam ikarantaha dhatavaha, adhitaha, agre ukarantaha dhatavaha, ukarantaha bhavaha dhatavasanti gane, yu mishrana mishranayohu. नु स्तुतौ टुक्षु शब्दे क्ष्णु तेजने ष्णु प्रस्रवणे द्यु अभिगमने षु प्रसवैश्वर्ययोः कु शब्दे नुङ् अपनयने इत्येते सामान्याः धातवः उकारान्ताः तत्र टुक्षु इत्यत्र आदिर्ण्यटुडवः इत्यनेन टु इत्यस्य इत्संज्ञा लोपः ष्णु इत्यत्र धात्वादेशस्सः इत्यनेन षकारस्य सकारः तथा नकारस्य नकारः स्नु इति भवति एवं षु इत्यत्रापि धात्वादेशस्सः इत्यनेन सु सो ऑल द सूत्रास शुड बी रिमेम्बर्ड एट एवरी स्टेप द प्राकृतिककार्याणि एते धातवः सामान्यधातवः ऊर्णुञ् आच्छादने रु शब्दे ष्टुञ् स्तुतौ इति त्रयः धातवः सन्ति तेषु कश्चित् विशेषः सो देर् इस् समथिङ्ग् स्पेशल् अबौट् दीस् त्री अदर् देन् दोस् द नार्मल् उकारान्तस् दीस् आर् आल् नार्मल् दट् इस् द यूजुवल् कार्यास् फार् उकारान्तस् विल् अप्लै सो वाट् आर् द नार्मल् कार्यास् फार् अन् उकारान्त धातु कः साधा सामान्यं कार्यं किं भवति Somebody wants to guess if it is pit then it will be sarvadhatu kaladate so you will get guna then if it is apit then you will get iyang vongo that will come because If it's ending in, because of dhatu, then you'll get yang vuang. Those are the two things I can think of. So that's it. So pitsu gunaha. So haladau piti gunaha, ajadau piti, gunaha avadeshaha. Haladau apiti, kimapi na bhavati. Ajadau apiti, achishna dhatu bhuvam. Bhyo yang vangau ityanena uvang adeshaha. So those are the normal karyas which we would predict for an ukaranta dhatu. Kaha visheshaha iti pashyamaha. Tata purvam kaschit prashnaha. How does shu escape shah pratyayasya? Shah pratyayasya. Sayam dhatu na pratyayaha. I think I got it. Ukara is it, right? No it. It is su. Okay, it's su. Yeah. Okay, so how does it escape it then? Huh? It's only for a pratyaya. Yeah, pratyaya seva shakara seitsamya.
Okay, so you didn't say that about shnu then. Shnu was... There also, I said it gets sakara desha, not shapratyasya. Dhatva desha saha, ityanena shakarasya sthane sakara desha. Shnu. Yeah, okay. Yeah, thank you. Thank you. तर्हि उकारान्तानां विशेषः कः इति चेत् उतो वृद्धिः लुकिहलि इति सूत्रमस्ति. उतः इति षष्ठी, वृद्धिः इति प्रथमा, लुकि इति सप्तमी, हलि इत्यपि सप्तमी. पिति सार्वधातुके इत्यनुवर्तते. उतः नाम उकारान्तस्य अङ्गस्य वृद्धिः भवति. कुत्र? हलादौ पिति सार्वधातुके. लुकि सति यत्र विकरणस्य लुक् भवति तत्र उकारान्तस्य अङ्गस्य वृद्धिः भवति हलादौ पिति सार्वधातुके गुणस्य अपवादः. सो ओवर् रूलिङ्ग् गुण इफ् इट् इस् अ हलादि पित् प्रत्यय इन् द अदादिगण लुकि अरिप्रध्वतेभ्यः शपः इत्यनेन शपो लुकि सति वृद्धिः भवति उकारान्तस्य. उकारान्तस्य अङ्गस्य वृद्धिः स्यात् लुकि सति हलादौ पिति सार्वधातुके इति सूत्रार्थः. सो यु ति शप् शपः लुक् सो दट् इस् अस्यूम्ड्. सो हलादि पित् सार्वधातुकप्रत्ययः लुकि सति वृद्धौ औकारः. सो यौति इति रूपम् औकारान्तानां कार्याणि हलादौ पिति उतो वृद्धिर्लुकिहलि इत्यनेन वृद्धिः. अजादौ पिति सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः अवादेशः. हलादौ अपिति न किञ्चित् कार्यम्. अजादौ अपिति अचिष्णुधातुभ्रुवाम् इत्यनेन उवङादेशः. सो दीस् आर् द कार्यास् फार् उकारान्तस् इन् द अदादिगण. सो यु इति धातोः हलादौ पिति वृद्धिः यौ यौति यौषि यौमि यौतु अयौत् अयौः इति. अजादौ पिति गुणः यु आनी यो आनी एचो अयवायावः इत्यनेन अवादेशे यवानि यवानि यवाव यवाम. हलादौ अपिति किमपि कार्यं नास्ति. अजादौ अपिति अचिष्णुधातुभ्रुवाम् इत्यनेन उवङादेशः. युवन्ति युवन्तु अयुवन् इत्येतानि रूपाणि. राव् महोदय. हरि ओम्, श्रूयते वा? श्रूयते. गुड् मार्निङ्ग्, हेपि न्यू इयर् टु एवरीबडी. यौति युतः युवन्ति यौषि युथः युथ यौमि युवः युमः यौतु युतात् युतां युवन्तु युहि युतात् युतं युतः युवानि युवावा युवामः यवानि यवानि सोरि यवानि यवावा यवामः लण्लकारे अयौत् अयुताम् अयुवन् अयौषि अयौः अयौः या अयौः अयुतम् अयुता अयवम् अयुव अयुव अयुम् अयुव अयुम् अयुम राइट ओके यूयात् यूयातां यूयुः यूयाः यूयातं यूयाता यूयां यूयाव यूयाम सम्यक् थैंक यू. सो सर्वेषां उकारान्तानां सो दोज़ विच वेर इन द
first column. So the normal ones, so all these have similar forms. Nu stutau nauti nutaha nuvanti iti kshauti kshutaha kshuvanti kshnauti kshnutaha kshnuvanti snauti snutaha snuvanti dyauti dyutaha dyuvanti sauti sutaha suvanti kauti kutaha kuvanti sarveshamapi samanani rupani nung apanayane iti dhatuhu nitvat ayam atmanepadi. So karyani to samanani tatra haladi pit pratyaha nasti atmanepada pratyayeshu ataha vriddhehe prasaktihi nasti haladi apitsu kimapi karyam na ajadau piti gunaha avadeshaha ajadau apiti uangadeshaha nute nuvate nuvate ityadini rupani. So anybody? Mahadevan. Nuvate. Nute. Sorry. Nute. Hmm. Nuvate. Nuvate. Nushe. Nuvate. Nubhe. Nube. Nubahe. Numahe. Hmm. Nutam. Nuvatam, Nuvatam, Nushme, Nuvatam, Nudvam, Nuvai, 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 Namai, Navai, Navavahai, Navamahai, Nuta, Annuta, Nuvatam, Annuta, sorry, Annuta, Annuvatam, Annuvata, Annutah, Annuvatam, Anubham, Anubi, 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 Anubahi, Anumahi, Nubita, Nubiyatam, Nubiran, Nubitha, Nubiyatham, Nubidvam, Nubiye, Nubivahi, Nubivahi. Yes. Thank you. So, evam samanyanam ukarantanam rupani bhavanti. So, the special ukarantas, this is, we will see in the next class. I could have prepared. I thought, well, since the number of slides was more, we can cover today with this. But, yeah. So, we will... look at the forms of the special ukaranta dhatus. What is there is some special karyas about these, and then proceed for the rest of the ajanta dhatus in the next class. Any questions? नो अस्तु येनाक्षर समाम्नायम अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. सो देयर इज अ क्वेश्चन, व्हेन वी फिनिश दिस गण व्हाट विल वी डू? वी विल डू अ रीकैप ऑफ द व्हाट एवर वी हैव लर्नड इन द सार्वधातुक खंड. And that's it for this course. So, I mean, we have to take the Ardhadhatuka Khanda next. But I'm not sure if it will be immediately or after a break. So, we'll definitely do the Ardhadhatuka Khanda in, you know, I mean, take it up as a separate course. Yes, because we can have this as Sarvadhatuka Khanda as separate. Yes. Has the last class been uploaded? Yes, it has been uploaded. I mean, I couldn't do it over the last month. I've uploaded it a couple of days ago. So you can just have a look at it.
Okay. Yeah, thank you.